लोकतयः शान्तिः वनस्पतयः शान्तिः स्वे देवाः शान्ति ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समेहसे ततो नो अवयन् कुरु सन्नः कुरु प्रजाभ्यो वयन्नः पशुभ्यः गणानान्द्वा गणपतिगं हवामहे प्रियाणान्द्वा प्रियपतिगं हवामहे निधीनान्द्वा निधिपतिगं हवामहे बसो ममाहमजानि गर्वदमा त्वमजासि गर्वदम्बा अम्बे अम्बिकिं बालिके नमानयति कसनः सुजति स्वतः सुभद्रिकां काम्पी लवासिनीं अभोसिमन्मग्नाधिपते नमः ॐ लक्ष्मीनाराभ्यां नमः ॐ उमामहेश्वराभ्यां नमः ॐ वाणीहिरण्यगर्भाभ्यां नमः ॐ सजीवरन्दराभ्यां नमः ॐ मातापिता गुरुजनकमलेभ्यो